ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ದುರ್ಗಾ ಸಪ್ತಶತಿ ಚಾಪ್ಟರ್ 4 ಚತುರ್ಥೋಧ್ಯಾಯ ಶಕ್ರಾದಯ ಸ್ತುತಿ. ಋಷಿರುವಾಚ ऋषिरुवाच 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 ಶಕ್ರಾದಯಃ ಸುರಗಣಾ ನಿಹತೇತಿ ವೀರ್ಯೇ शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये ತಸ್ಮಿನ್ ದುರಾತ್ಮನಿ ಸುರಾರಿಬಲೆ ಚ ದೇವ್ಯಾ तस्मिन् दुरात्मनि सुरारिबले च देव्या तस्मिन् दुरात्मनि सुरारिबले च देव्या तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनम्रशिरोदरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः देव्या यया ततमिदम् देव्यायया ततमिदं देव्यायया ततमिदं देव्यायया ततमिदं जगदात्मशक्त्या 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 निःशेषदेवगणशक्तिसमूहमूर्त्या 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 तामम्बिकाम् अखिलदेवमहर्षिपूज्याम् तामम्बिकाम् अखिलदेवमहर्षिपूज्याम् तामम्बिकामखिलदेवमहर्षिपूज्याम् तामम्बिकामखिलदेवमहर्षिपूज्याम् भक्त्या नतास्म विदधातु शुभानि सा नः भक्त्या नता स्म विदधातु शुभानि सा नः भक्त्या नता स्म विदधातु शुभानि सा नः भक्त्या नता स्म विदधातु शुभानि सा नः यस्याः प्रभावमतुलं भगवाननन्तो यस्याः प्रभावमतुलं भगवाननन्तो यस्याः प्रभावमतुलं भगवाननन्तो यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च ब्रह्मा हरश्च न हि वक्तुमलं बलं च ब्रह्मा हरश्च न हि वक्तुमलं बलं च ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय सा चण्डिकाखिलजगत्परिपालनाय सा चण्डिकाखिलजगत्परिपालनाय सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु
नाशाय चाशुभभयस्य मतिं करोतु नाशाय चाशुभभयस्य मतिं करोतु नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः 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 पापात्मनां कृतधियां हृदयेषु बुद्धिः पापात्मनां कृतधियां हृदयेषु बुद्धिः पापात्मनां कृतधियां हृदयेषु बुद्धिः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा श्रद्धा सतां कुलजनप्रभवस्य लज्जा श्रद्धा सतां कुलजनप्रभवस्य लज्जा श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां न तास्म परिपालय देवि विश्वम् तां त्वां नता स्म परिपालय देवि विश्वम् तां त्वां नता स्म परिपालय देवि विश्वम् तां त्वां नता स्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चातिवीर्यमसुरक्षयकारि भूरि किं चातिवीर्यमसुरक्षयकारि भूरि किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवातियानि किं चाहवेषु चरितानि तवातियानि किं चाहवेषु चरितानि तवातियानि किं चाहवेषु चरितानि तवातियानि सर्वेषु देव्यसुरदेवगणादिकेषु सर्वेषु देव्यसुरदेवगणादिकेषु सर्वेषु देव्यसुरदेवगणादिकेषु सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर् हेतुः समस्तजगतां त्रिगुणापि दोषैर् हेतुः समस्तजगतां त्रिगुणापि दोषैर् हेतुः समस्तजगतां त्रिगुणापि दोषैर् न ज्ञायसे हरिहरादिभिरप्यपारा न ज्ञायसे हरिहरादिभिरप्यपारा न ज्ञायसे हरिहरादिभिरप्यपारा न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत सर्वाश्रयाखिलमिदं जगतं शभूत सर्वाश्रयाखिलमिदं जगदंशभूतम् सर्वाश्रयाखिलमिदं जगतं शभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या अव्याकृता हि परमा प्रकृतिस्त्वमाद्या अव्याकृता हि परमा प्रकृतिस्त्वमाद्या अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन
यस्याः समस्ता सुरता समुदीरणेन यस्याः समस्तसुरता समुदीरणेन यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी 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 स्वाहासि वै पितृगणस्य च तृप्तिहेतुर् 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 उच्चार्यसे त्वमत एव जनैः स्वधा च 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 या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर् मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर् विद्यासि सा भगवती परमाहि देवी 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 शब्दात्मिका सुविमलर्ग्यजुषां निदानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् Is that correct, Guruji? करेक्ट शब्दात्मिका सुविमलर्घ्यजुषां निधानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् उद्गीतरम्यपदपाटवताञ्च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिता किल शास्त्रसारा मेधासि देवि विदिता किल शास्त्रसारा मेधासि देवि विदिताखिल शास्त्रसारा मेधासि देवि विदिताखिल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा
दुर्गासि दुर्गभवसागरनौरसङ्ग दुर्गासि दुर्गभवसागरनौरसङ्ग दुर्गासि दुर्गभवसागरनौरसङ्ग दुर्गासि दुर्गभवसागरनौरसङ्ग श्रीः कैटभारिहृदयैककृताधिवासा श्रीः कैटभारिहृदयैककृताधिवासा श्रीः कैटभारिहृदयैककृताधिवासा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा Gauri is not small in yours. in this book Gauri Dirgham was there. Okay. Gauri, Gauri त्वमेव शशिमौलिकृतप्रतिष्ठा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालं दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालं दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् उद्यच्छशाङ्कसदृशच्छवियन्न सद्यः उज्जच्छशाङ्कसदृशच्छवियन्न सद्यः उज्जच्छशाङ्कसदृशच्छवियन्न सद्यः उज्जच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रम् प्राणान्मुमोच महिषस्तदतीव चित्रम् प्राणान्मुमोच महिषस्तदतीव चित्रम् प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन कैर्जीव्यते हि कुपितान्तकदर्शनेन कैर्जीव्यते कुपितान्तकदर्शनेन कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय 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 सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशय
सद्यो विनाशयसि कोपवती कुलानि. विज्ञानमेतद्धदु नैव यदस्तमेतन्. Guruji, in this book, Vijnata, is it Ah, Vijnata? Vijnata is correct. Vijnatametadhadu naiva yadastametan. विज्ञातमेतदधुनैव यदस्तमेतन्. विज्ञातमेतदधुनैव यदस्तमेतन्. विज्ञातमेतदधुनैव यदस्तमेतन्. नीतं बलं सुविपुलं महिषासुरस्य. नीतं बलं सुविपुलं महिषासुरस्य. नीतं बलं सुविपुलं महिषासुरस्य. नीतं बलं सुविपुलं महिषासुरस्य. ते सम्मता जनपदेषु धनानि तेषाम्. ते सम्मता जनपदेषु धनानि तेषां. ते सम्मता जनपदेषु धनानि तेषां. ते सम्मता जनपदेषु धनानि तेषां. तेषां यशांसि न च सीधति बन्धुवर्गः. तेषां यशांसि न च सीदति बन्धुवर्गः. तेषां यशांसि न च सीदति बन्धुवर्गः. तेषां यशांसि न च सीदति बन्धुवर्गः. धन्यास्त एव निभृतात्मजभृत्यधारा. धन्यास्त एव निभृतात्मजभृत्यदारा. धन्यास्त एव निभृतात्मजभृत्यदारा. धन्यास्त एव निभृतात्मजभृत्यदारा. येषां सदाभ्युदयधा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. धर्म्याणि देवि सकलानि सदैव कर्माणि. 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 अत्यादृतः प्रतिदिनं सुकृती करोति. अत्याधृतः प्रतिदिनं सुकृती करोति. Is it Guruji? Is it yatya or atya Guruji? See, it's coming with karman, right? So if you're saying together, it will be karman yatyadritah pratidinam sukruti karoti. If you're splitting, you should have it as atyadritah pratidinam. So either way is fine. Okay. So, धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृत प्रतिदिनं सुकृती करोति. Dritah, because visarga followed by Yes, Guruji, sorry. धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं सुकृती करोति. धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं सुकृती करोति. धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं धर्म्याणि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं सुकृती करोति. स्वर्गं प्रयाति च ततो भवति प्रसादात्. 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 लोकत्रयेऽपि फलदा ननु देवि तेन. लोकत्रयेऽपि फलदा ननु देवि तेन. लोकत्रयेऽपि फलदा ननु देवि तेन. लोकत्रयेऽपि फलदा ननु देवि तेन.
दुर्गे स्मृता हरसि भीतिमशेषजन्तोस् दुर्गे स्मृता हरसि भीतिमशेषजन्तोस् दुर्गे स्मृता हरसि भीतिमशेषजन्तोस् दुर्गे स्मृता हरसि भीतिमशेषजन्तोस् स्वस्तैः स्मृता मतिमतीव शुभां दधासि स्वस्थैः स्मृता मतिमतीव शुभां ददासि स्वस्थैः स्मृता मतिमतीव शुभां ददासि स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वधन्या दारिद्र्यदुःखभयहारिणि का त्वदन्या दारिद्र्यदुःखभयहारिणि का त्वदन्या दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते येभिर्हतैर्जगदुपैति सुखं तथैते येभिर्हतैर्जगदुपैति सुखं तथैते येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् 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 सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म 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 सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता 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 इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः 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 शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम्
यन्नागता विलयमंशमधिन्दुखण्ड यन्नागता विलयमंशुमदिन्दुकण्ठा यन्नागता विलयमंशुमदिन्दुकण्ठा यन्नागता विलयमंशुमदिन्दुकण्ठा योग्याननं तव विलोकयथा तदेतत्. Sir, Guruji, here it is yatam tadetat. Okay. How do You can do it as yatam. Okay. योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलम्. दुर्वृत्तवृत्तशमनं तव देवि शीलम् दुर्वृत्तवृत्तशमनं तव देवि शीलम् दुर्वृत्तवृत्तशमनं तव देवि शीलम् रूपं तथैतदविचिन्त्यमतुल्यमन्यैः. रूपं तथैतदविचिन्त्यमतुल्यमन्यैः रूपं तथैतदविचिन्त्यमतुल्यमन्यैः रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणाम्. वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम्. वैरिष्वपि प्रकटितैव दया त्वयेत्थम् वैरिष्वपि प्रकटितैव दया त्वयेत्थम् वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य. केनोपमा भवतु तेऽस्य पराक्रमस्य केनोपमा भवतु तेऽस्य पराक्रमस्य केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र. रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा. चित्ते कृपा समरनिष्ठुरता च दृष्टा चित्ते कृपा समरनिष्ठुरता च दृष्टा चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि. त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन. त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्ध्नि तेऽपि हत्वा. त्रातं त्वया समरमूर्धनि देपि हत्वा त्रातं त्वया समरमूर्धनि देपि हत्वा त्रातं त्वया समरमूर्धनि देपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तम्. नीतादिवं रिपुगणा भयमप्यपास्तम् नीतादिवं रिपुगणा भयमप्यपास्तम् नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन्नमस्ते. अस्माकमुन्मदसुरारि भवं नमस्ते
अस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते Thank you. Om Shri Jagadambarpanamastu. ॐ श्री जगदम्बार्पणमस्तु।